शिवं शरण्यमीशानम् भक्तपालनतत्परम् अनाथनाथमव्यग्रम् वन्दे देवं महेश्वरम् भवबन्धविमुक्तारं संसारार्णवतारकं कृपया पालयस्वाशु शम्भो मे हृदि संस्थितः चन्द्रकान्तिमुखं शान्तं गङ्गाधरमन्युत्तमम् भक्तानां सर्वकामार्थं ददाति परमेश्वरः व्याघ्रचर्माम्बरधरं नागभूषणभूषितं डमरुनादसंयुक्तं वन्दे रुद्रं सनातनं त्रिनेत्रं तेजसा राशिं कालकालं कृपाकरं नमामि शङ्करं देवं सर्वलोकनमस्कृतं बिल्वपत्रप्रियं देवं गन्धपुष्पसमर्चितं भक्तभावेन सम्पूज्यं वन्दे शम्भुं सदाशिवं शिवनामामृतं दिव्यं पापनाशनं कारकम् यः पठेन्नित्यभक्त्या वै तस्य सौख्यं प्रवर्धते महाकालं महेशानं विश्वनाथं दयानिधं करुणामृतवर्षेण पालयस्व नमोऽस्तु ते रुद्राक्षभूषणं देवं भस्मलेपनसुन्दरं नन्दिवाहनम् आरूढं वन्दे शम्भुं निरञ्जनं सदाशिवं सदानन्दं सर्वमङ्गलकारकम् भक्तहृदयवासिनं नमामि शिवमीश्वरम् हर हर महादेव ॐ नमः शिवाय शिवं शरण्यमीशानं भक्तपालनतत्परम् अनाथनाथमव्यग्रं वन्दे देवं महेश्वरम् भवबन्धविमोक्तारं संसारार्णवतारकं कृपया पालयस्वाशु शम्भो मे हृदि संस्थितः चन्द्रकान्तिमुखं शान्तं गङ्गाधरमन्युत्तमम् भक्तानां सर्वकामार्थं ददाति परमेश्वरम् व्याघ्रचर्माम्बरधरं नागभूषणभूषितं डमरुनादसंयुक्तं वन्दे रुद्रं सनातनं त्रिनेत्रं तेजसा राशिं कालकालं कृपाकरं नमामि शङ्करं देवं सर्वलोकनमस्कृतं बिल्वपत्रप्रियं देवं गन्धपुष्पसमर्चितं भक्तभावेन सम्पूज्यं वन्दे शम्भुं सदाशिवं शिवनामामृतं दिव्यं पापनाशनं कारकम् यः पठेन्नित्यभक्त्या वै तस्य सौख्यं प्रवर्धते महाकालं महेशानं विश्वनाथं दयानिधिं करुणामृतवर्षेण पालयस्व नमोऽस्तु ते रुद्राक्षभूषणं देवं भस्मलेपनसुन्दरं नन्दिवाहनम् आरूढं वन्दे शम्भुं निरञ्जनं सदाशिवं सदानन्दं सर्वमङ्गलकारकं भक्तहृदयवासिनं नमामि शिवमीश्वरम् हर हर महादेव ॐ नमः शिवाय शिवं शरण्यमीशानं भक्तपालनतत्परम् अनाथनाथमव्यग्रं वन्दे देवं महेश्वरम् भवबन्धविमोक्तारं संसारार्णवतारकं कृपया पालयस्वाशु शम्भो मे हृदि संस्थितः चन्द्रकान्तिमुखं शान्तं गङ्गाधरमन्युत्तमम् भक्तानां सर्वकामार्थं ददाति परमेश्वरः व्याघ्रचर्माम्बरधरं नागभूषणभूषितं डमरुनादसंयुक्तं वन्दे रुद्रं सनातनं त्रिनेत्रं तेजसा राशिं कालकालं कृपाकरं नमामि शङ्करं देवं सर्वलोकनमस्कृतं बिल्वपत्रप्रियं देवं गन्धपुष्पसमर्चितं भक्तभावेन सम्पूज्यं वन्दे शम्भुं सदाशिवं शिवनामामृतं दिव्यं पापनाशनं कारकम् यः पठेन्नित्यभक्त्या वै तस्य सौख्यं प्रवर्धते महाकालं महेशानं विश्वनाथं दयानिधिं
रुद्राक्षभूषणं देवं भस्मलेपनसुन्दरं नन्दिवाहनम् आरूढं वन्दे शम्भुनिरञ्जनं सदाशिवं सदानन्दं सर्वमङ्गलकारकं भक्तहृदयवासिनं नमामि शिवमीश्वरम् हर हर महादेव ॐ नमः शिवाय शिवं शरण्यमीशानं भक्तपालन तत्परम् अनाथनाथमव्यग्रं वन्देवं महेश्वरम् भवबन्धविमोक्तारं संसारानवतारकं कृपया पालयस्वाशु शम्भो मे हृदि संस्थितः चन्द्रकान्तिमुखं सन्दं गङ्गाधरमन्युत्तमम् भक्तानां सर्वकामार्थं ददाति परमेश्वर व्याघ्रचर्माम्बरधरं नागभूषणभूषितं डमरुनादसंयुक्तं वन्दे रुद्रं सनातनं त्रिनेत्रं तेजसा राशिं कालकालं कृपाकरं नमामि शङ्करं देवं सर्वलोकनमस्कृतम् बिल्वपत्रप्रियं देवं गन्धपुष्परसमर्चितम् भक्तभावेन सम्पूज्यं वन्दे शम्भुं सदाशिवम् शिवनामामृतं दिव्यं पापनाशनं कारकं यः पठेन्नित्यभक्त्या वै तस्य सौख्यं प्रवर्धते महाकालं महेशानं विश्वनाथं दयानिधिं करुणामृतवर्षेण पालयस्व नमोऽस्तु ते रुद्राक्षभूषणं देवं भस्मलेपनसुन्दरं नन्दिवाहनम् आरूढं वन्दे शम्भुं निरञ्जनं सदाशिवं सदानन्दं सर्वमङ्गलकारकं भक्तहृदयवासिनं नमामि शिवमीश्वरम् हर हर महादेव ॐ नमः शिवाय शिवं शरण्यमीशानं भक्तपालन तत्परम् अनाथनाथमव्यग्रं वन्दे देवं महेश्वरम् विमोक्तारं संसारार्णवतारकं कृपया पालयस्वाशु शम्भो मे हृदि संस्थितः चन्द्रकान्तिमुखं शन्तं गङ्गाधरमन्युत्तमम् भक्तानां सर्वकामार्थं ददाति परमेश्वरः व्याघ्रचर्माम्बरधरं नागभूषणभूषितं गमरुनादसंयुक्तं वन्दे रुद्रं सनातनं